मम नाम विश्रुतः। अहं पोर्ट्ल्याण्ड् संस्कृतकेन्द्रस्य छात्रः अस्मि। अहम् अस्मिन् वर्षस्य YLSP परियोजनार्थं छन्दशास्त्रस्य विषये एकं चित्रमुद्रणं कृतवान्। सर्वे एतत् मुद्रणं दृष्ट्वा आनन्दिताः भवेयुः इति मम आशः। धन्यवादः। लैब्नेस् 1787तमे वर्षे बैनरी पद्धतिं निर्मितवान् इति बहवः चिन्तयन्ति, किन्तु सत्यं तु एतत्। बैनरी पद्धतिः प्रायः 2300 वर्षेभ्यः पूर्वमेव भारते ज्ञाता आसीत्। एतां पद्धतिं पिङ्गलः नाम विद्वान् निर्मितवान्। एषः प्रथमसङ्गणकस्य आविष्कारात् अपि प्रायः 2000 वर्षेभ्यः पूर्वम् आसीत्। पिङ्गलस्य ग्रन्थः छन्दशास्त्रम् इति प्रसिद्धः। सः ग्रन्थः ईसापूर्वे 2. शताब्दे लिखितः। अस्मिन् ग्रन्थे 8 अध्यायाः सन्ति। सूत्ररूपेण लघुवाक्यानि तत्र लिखितानि सन्ति। पश्चात् 10तमे शताब्दे हलायुधः नाम गणितज्ञः एतानि सूत्राणि स्पष्टतया विवृतवान्। तदा ज्ञातं यत् पिङ्गलः वस्तुतः बैनरी पद्धतिं प्रयुक्तवान् आसीत्। संस्कृते 2 प्रकारौ अक्षरौ स्तः, गुरु तथा लघु। गुरु अक्षरं दीर्घस्वरयुक्तं भवति, लघु अक्षरं ह्रस्वस्वरयुक्तं भवति। एते एव आधुनिकबैनरी पद्धत्याः 1 तथा 0 इव सन्ति। पिङ्गलस्य पद्धत्यां लघु 0 अस्ति, गुरु 1 अस्ति। प्रत्येकः संस्कृतश्लोकः निश्चितस्थिरायाम गुरुलघु अक्षराणां क्रमः भवति। एषः क्रमः छन्दः इति कथ्यते। तस्मिन् काले कवयः ज्ञातुम् इच्छन्ति स्म यदि 6, 8 अथवा 10 अक्षराणि सन्ति तर्हि कति विधानि गुरुलघुक्रमाणि सम्भवन्ति। यज्ञेषु अपि विशिष्टछन्दसाम् आवश्यकता आसीत्। अतः पिङ्गलः सर्वेषां सम्भवतिक्रमाणां गणनायै एकां पद्धतिं निर्मितवान्। अनेके छन्दसः आसन्, गायत्री, अनुष्ठुप्, बृहति इत्यादयः। पिङ्गलः 3 अक्षराणि एकीकृत्वा गणः इति नाम दत्तवान्। एषः आधुनिक 3-बिट् बैनरी सीक्वेन्स् इव अस्ति। प्रत्येकः छन्दः अनेकगणानां क्रमः भवति। एषा पद्धतिः विभागात्मकः तथा क्रमबद्धा आसीत्। आधुनिककाले ASCII एन्कोडिङ्ग् यथा कार्यं करोति तथैव एषा प्राचीनभारतीयपद्धतिः आसीत्। पिङ्गलेन 6 प्रत्ययाः वर्णिताः। एते अल्गोरिदम्स् इव सन्ति। प्रथमः प्रत्ययः प्रस्तारः। प्रस्तारः इति विस्तारः इत्यर्थः। अयं प्रत्ययः सर्वान् सम्भवितान् छन्दे क्रमान् क्रमशः जनयति। एषः पद्धतिः 2 आधारसङ्ख्याक्रमस्य सर्वान् संयोगान् प्रदर्शयन्ति। द्वितीयः प्रत्ययः नष्टम् इति लुप्तम् इत्यर्थः। अयं विधिः निदर्शनं तस्य दत्तात् क्रमाङ्कात् पुनः निर्मात्। एषः दशमानसङ्ख्यायाः 2 आधारसङ्ख्यायां परिवर्तनं डेसिमल् टु बैनरी कन्वर्जन् इव अस्ति। तृतीयः प्रत्ययः उद्दिष्टम् इति लक्ष्यरूपेण निर्देशः इत्यर्थः। अयं विधिः दत्तात् निदर्शनात् तस्य क्रमाङ्कं निर्माति। एषः 2 आधारसङ्ख्यायाः दशमानसङ्ख्यायां परिवर्तनम् इव अस्ति।
चतुर्थः तथा पञ्चमः प्रत्ययः लाघक्रिया तथा संख्या। एतैः विशिष्टसंख्यायुक्त गुरु अक्षराणां गुणानां कुरुतः। उदाहरणार्थं 6 अक्षरयुक्तेषु छन्देषु यदि केवलं 2 गुरु अक्षरे स्तः तर्हि कतयः संयोगाः सन्ति? पिङ्गलः मेरुप्रस्तारः नाम एकं प्रसिद्धं चित्रम् अपि वर्णितवान्। एषः अधुना पास्कल्स् ट्रयाङ्गल् इति नाम्ना प्रसिद्धः। किन्तु पिङ्गलः एतत् प्रायः ईसापूर्वे 2य-शताब्दे एव वर्णितवान्। षष्ठः प्रत्ययः अध्वयोगः। अध्वयोगः गणयति यत् सर्वान् छन्दान् लेखितुं तालपत्रं कियत् दीर्घं भवेत्। पिङ्गलः ज्ञातुम् इच्छति स्म सर्वे छन्दाः वस्तुतया एकस्मिन् तालपत्रे लेखितुं शक्यन्ते वा? अस्य गणनायां सः एकां विशेषपद्धतिं प्रयुक्तवान्। एषा मॉडर्न् क्रिप्टोग्राफी तथा फास्ट् एक्स्पोनेन्शियेशन् इत्येतयोः सदृशी आसीत्। उदाहरणार्थं 2 to the power of 10 इत्यस्य गणनायां सामान्यपद्धत्यां 9 मल्टिप्लिकेशन्स् आवश्यकानि। किन्तु पिङ्गलस्य पद्धतिः प्रत्ययम् उपयुज्य अल्पसमयेन उत्तरं प्राप्तुं शक्नुमः। एवं सः बहुवारं गुणनं विना शीघ्रं गणनां करोति स्म। पश्चिमदेशीयविद्वांसः पिङ्गलस्य ग्रन्थं दृष्टवन्तः किन्तु ते अस्य मूल्यं न अङ्गीकृतवन्तः। ते संस्कृतं केवलं काव्यभाषा इति मन्यन्ते स्म, विज्ञानभाषे इति न। ते छन्दशास्त्रं केवलं पोयट्री मैन्युअल् इति अवदान्। किन्तु वस्तुतः अस्मिन् ग्रन्थे गणितं, विधिनियमः, द्विक्रमपद्धतिः, संयोजनगणितम् इत्यादीन गूढतया निहितानि सन्ति। पिङ्गलस्य विषये अधिकं न ज्ञायते। केचन वदन्ति यत् सः पाणिनेः भ्राता इति। पिङ्गलस्य पद्धतिः भारते शताब्दानां पर्यन्तम् अध्यापिता आसीत्। 8th शताब्दे वीरहङ्का अपि एतां पद्धतिम् उपयोगं कृत्वा फिबोनाची सीरीस् प्रकाशितवान्। फिबोनाची नाम्ना गणितज्ञस्य जन्मनः पूर्वमेव। अतः संस्कृतं केवलं काव्यस्य भाषा नास्ति, सा गणितस्य, तर्कस्य, विज्ञानस्य च अपि महान् आधारः अस्ति।